श्री गुरुभ्यो नमः श्रीमद्भगवद्गीता पदुनाल्गव अध्यायं गुणत्रयविभागयोगं पदकोण्डवश्लोकम् सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं सत्वमित्युत శరీరేంద్రియములందును మనస్సునందును చైతన్యము వివేక శక్తి ఉత్పన్నమైనప్పుడు సత్వగుణము వృద్ధి చెందును దేహేస్మిన్ सर्वद्वारेषु देहेस्मिन् प्रकाश प्रकाश उपजायते उपजायते प्रकाश उपजायते प्रकाश उपजायते सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानम् ज्ञानम् यदा यदा तदा तदा विद्यात् विद्यात् ज्ञानम् यदा तदा विद्यात् ज्ञानम् यदा तदा विद्यात् विवृद्धम् विवृद्धं सत्वमित्युत सत्त्वमित्युता विवृद्धं सत्वमित्युता विवृद्धं सत्त्वमित्युता ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युता ज्ञानं यदा तदा विद्याद्विवृद्धं सत्वमित्युता सर्वद्वारेषु सर्वद्वारेषु देहेऽस्मिन् देहेस्मिन् सर्वद्वारेषु देहेस्मिन् सर्वद्वारेषु देहेस्मिन् प्रकाश प्रकाश उपजायते उपजायते प्रकाश उपजायते प्रकाश उपजायते सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानम् ज्ञानम् यदा यदा तदा तदा विद्यात् विद्यात् ज्ञानम् यदा तदा विद्यात् ज्ञानम् यदा तदा विद्यात् विवृद्धम् विवृद्धम् सत्वमित्युता सत्त्वमित्युता विवृद्धं सत्वमित्युता विवृद्धं सत्त्वमित्युता ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत ज्ञानम् यदा तदा विद्याद्विवृद्धम् सत्वमित्युता देहेऽस्मिन् प्रकाश उपजायते प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युता विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेस्मिन् सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युता विवृद्धं सत्त्वमित्युता

ज्ञानं यदा तदा विद्यात् विवृद्धम् सत्त्वमित्युता सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते यदा तदा विद्यात् विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानम् यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानम् यदा तदा विद्यात् विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धम् सत्वमित्युता सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते

सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं विद्याद्वृद्धुत ज्ञानं यदा तदा विद्याद्विवृद्धं सत्त्वमित्युत सर्वद्वारेषु देहेस्मिन् ज्ञानं यदा तदा विद्याद्विवृद्धं सत्वमित्युत ज्ञानं यदा तदा विद्याद्विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं विवृद्धुता सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानम् यदा तदा विद्याद्विवृद्धं सत्वमित्युता सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते यदा तदा विद्याद्विवृद्धं सत्वमित्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृद्धं सत्त्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानम् यदा तदा विद्याद्विवृद्धम् सत्त्वमित्युत सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानम् यदा तदा विद्याद्विवृद्धम् सत्त्वमित्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानम् यदा तदा विद्याद्विवृद्धम् सत्त्वमित्युत सर्वम् श्रीकृष्णार्पणमस्तु